नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां हार्दं स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना मुम्बईनगरस्य नौसैनिकगृहे INS सूरत्, INS नीलगिरि, INS वाघशीर् इति त्रीणि अग्रपङ्क्तिनौसैनाविमानानि भारतीयनौसेनायां सम्मिलितानि। अस्मिन् अवसरे प्रधानमन्त्रिणा उक्तं यत् एतानि विमानानि भारतीयरक्षाबलस्य सुदृढीकरणाय आत्मनिर्भरभारतस्य उपक्रमस्य च कृते महत्त्वपूर्णम् अस्ति। विदेशमन्त्री एस जयशङ्करः स्पेनदेशस्य राष्ट्रपतिः पेड्रो साञ्चेज इत्यनेन सह मिलितवान्। अवधेयं वर्तते यत् डॉक्टर जयशङ्करः स्पेनदेशस्य द्विदिवसीययात्रायां वर्तते। सामाजिकमाध्यमेषु डॉक्टर जयशङ्करः राष्ट्रपतेः भारतस्य सफलयात्रायाः स्मरणं कृत्वा दीर्घकालीनसहयोगस्य पुष्टिं कृतवान्। सः स्पेनदेशस्य राष्ट्रपतिं मैड्रिड नगरे आयोजितानां चर्चानां विषये द्वयोः देशयोः परस्परसंवादस्य प्रगतिविषये अपि बोधितवान्। हिमाचलप्रदेशस्य मुख्यमन्त्री सुखविन्दर सिंह सुक्खुः नवदेहल्यां नवकाङ्ग्रेस् मुख्यालयस्य इन्दिराभवनम् इत्यस्य उद्घाटनसमारोहे भागं गृहीतवान्। भारतीयराष्ट्रीयकाङ्ग्रेस् अध्यक्षः मल्लिकार्जुन खड्गे, काङ्ग्रेस् संसदीयदलाध्यक्षा सोनिया गान्धी च नव-ए-कोटला-मार्गस्थे अखिलभारतीयकाङ्ग्रेस् समितेः मुख्यालयस्य उद्घाटनम् अकुर्वन्। नवदेहल्याम् आयोजिते खो-खो विश्वकप् क्रीडायां भारतेन पुरुष-महिलादलाभ्यां विजयस्य आरम्भः कृतः। प्रियङ्का इंग्लैण्ड् इत्यस्याः नेतृत्वे महिलादलेन प्रथमे मेलने दक्षिणकोरियादेशं महता अन्तरेण पराजितम्। एतस्य विजयस्य कारणेन महिलादलं समूहस्य शीर्षस्थानं प्राप्तवान्। एतदतिरिक्तं प्रतीकवैकरस्य नेतृत्वेन पुरुषदलेन ब्राज़ीलदेशस्य उपरि 64-43 अङ्कैः विजयः प्राप्तः। पुरुषदलम् अपि क्रमशः 2 विजयौ कृत्वा समूहस्य शीर्षस्थाने अस्ति। भारतीयमहिलाक्रिकेट्दलेन तृतीय एकदिवसीयक्रीडायाम् आयर्लैण्ड् देशं 4,300 धावनाङ्कैः पराजित्य शृङ्खलायां विजयः प्राप्तः। अस्यां शृङ्खलायां भारतीयमहिलादलेन आयर्लैण्ड् देशं 3-0 इति अन्तरालेन शृङ्खला विजिता इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।